सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन महात्मा ग्रामं ग्रामं गत्वा उपदेशं करोति स्म। भिक्षायाचनेन यत् प्राप्यते ततः उदरं पूरयति स्म च। अथ कदाचित् सः कस्यचित् गृहस्य पुरतः स्थित्वा उच्चस्वरेण अवदत्, भवति भिक्षां देहि। तत्तु निर्धनगृहं। गृहे ज्येष्ठः कोऽपि न आसीत्। महात्मनः ध्वनिं श्रुत्वा काचित् बालिका गृहात् बहिः आगत्य अवदत्, आर्य, वयं नितरां निर्धनाः, दानयोग्यं किमपि नास्ति गृहे। वत्से, अलं चिन्तय, दानक्रिया एव मुख्या, न तु किं वस्तु दीयते इत्येतत्। गृहस्य पुरतः धूलिः तु अस्ति एव ननु, तामेव देहि, महात्मना उक्तं। बालिका किञ्चित् अग्रे आगत्य अवनम्य मुष्ट्या धूलिं गृहीत्वा महात्मनः पात्रे स्थापितवती। दीर्घायुष्मती भव इति आशीर्वादं कृत्वा महात्मा ततः निर्गतवान्। एतत् सर्वं दृष्टवान् शिष्यः किञ्चित् दूरं गत्वा पृष्टवान्, गुरुवर्य, धूलिः भक्षणार्हा न भवति, तस्याः प्राप्त्या भवतः न किमपि प्रयोजनं, तस्याः दात्र्याः अपि न कोऽपि लाभः। एवं स्थिते अपि भिक्षारूपेण धूलिः किमर्थं याचिता? तदा महात्मा हसन् उक्तवान्, भोः, भिक्षारूपेण धूल्याः प्राप्त्या न किमपि प्रयोजनम् इति मा चिन्तय, ततः किञ्चन विशिष्टं प्रयोजनम् अस्ति एव। गृहम् आगताय भिक्षारूपेण यथाशक्ति किमपि देयम्, एषः धर्मः। सः धर्मः अवश्यमेव पालनीयः इति भावः एतस्याः घटनायाः कारणतः तस्यां बालिकायाम् उत्पन्नः। एतदेव महत्फलम्। एतदवसरे सा दानं यदि न अकरिष्यत् तर्हि अग्रे अपि दाननिराकरणबुद्धिः तस्यां प्रवृद्धा अभविष्यत्। तया अद्य धूलिः एव दत्ता स्यात्, किन्तु ततः दानबुद्धिः तु सम्पोषिता अभवत्। एतदेव महत्प्रयोजनं नाम।